हरये नमः। क्रमेण सर्गे परिवर्तमाने कदापि दिव्याः सनकादयस्ते भवत्पिलोकाय विकुण्ठलोकं प्रभेदिरे मारुतमन्दिरेश मनोज्ञनैः श्रेयसकाणनाट्यैः अनेकवाभीमणिमन्दिरैश्च अनोपमं तं भवतो निकेतं मुनीश्वराः प्राभुरदीदकश्याः भवत्तितृष्टुन् भवनं विविष्णुन् स्वास्तौ जयस्तान् विजयोऽप्यरुन्दां देशां च चित्ते पदमापगोप सर्वं भवत्प्रेरणयैव भूमन् वैकुण्ठलोकानुचितप्रचेष्टौ कष्टौ युवां दैत्यगतिं भजेतम् इति प्रसप्तौ भवताश्रितौ तौ हरिस्मृतिर्नो स्वितिनेमतुस्तान् तदेतदा ज्ञाय भवानवाप्तः सहैव लक्ष्म्या बहिरम्बुजाश ककेश्वरां सा पितचारुबाहुः आनन्दयं स्थानभिराममूर्त्या प्रसाद्य कीर्भिः सुभदो मुनीन्द्रान् अनिन्यदानाता पदपार्श्वतौ तौ सम्ब्रह्मयोगेन भवस्त्रिभिर्माम् उपेदमित्यातकृपम्यकातीः ततीयभृत्या वदकश्च पातौ सुरारिवीरौ उदितौ तितौ त्वौ सन्ध्यासमुत्पादनकष्टसेष्टौ यमौ च लोकस्य यमाविनान्यौ हिरण्यपूर्वः कशिबुक्किलैकः परो हिरण्याक्ष इति प्रतीतः उपवन्नादमशेषलोकं वृषाण्यरुन्धां निजवासनां तौ तयोर्हिरण्याश महासुरेन्द्रो रणाय धावन् ननवाप्तवैरी भवत्प्रियांक्ष्मां सलिले निमज्य ससारकस्कर्वात् विनदन् गतावान् ततो जले सात् सदृशम्भवं तं निशम्य बप्राम् अगवेशयं स्वां भक्तैर्यतृष्यः सकृपाणि ते त्वं निरुन्दिरोकान् परुतालयेश। गोपिका जीवनस्मरणं गोविन्द गोविन्द श्रीहरे नमः।